अष्टोऽध्यायः। हरि ॐ मा वयगुं सोमव्रते तव मनस्तनुखुबिभ्रतः प्रजावन्तः सचेमहि। एखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्व स्वाहैखते रुद्रभाग आखुस्ते पशुः। अवरुद्रमदिमज्जवदेवन्त्र्यम्बकं यथा नो वस्य संस्करद्यथा नः श्रेयसस्करद्यथा नो व्यवसाययात। भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजं सुखं मेखाय मेख्यै। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं उर्वारुकमिव वन्दनादितो मुक्षीयमामुतः। एतते रुद्रा वसन्तेन परो मूजवतोतीः अवततधन्वापि नाकावसः कृत्तिवासा अहिगुंसन्नः शिवोति। त्र्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं जिद्देवेखुत्र्यायुखं तन्नो अस्तु त्र्यायुखं। शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः। निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ।